नमो नमः श्रीमात्रे नमः। ओम खं ब्रह्म। अद्य वयं रामाभ्युदयम् इति नाटकस्य 35 भागस्य विषये आलोचनां करिष्यामः। तर्हि अयान्तु विषयारम्भं कुर्मः। रामाभ्युदयं कीदृशं काव्यं भवति? दृश्यकाव्यं। रामाभ्युदयं नाटकस्य रूपककारः कः? यशोवर्मा। यशोवर्मा कुत्र राजा आसीत्? कान्यकुब्जे। यशोवर्मणः समयः कः? 760तः 790 विक्रमाब्दम् अभितः। रामाभ्युदय नाटके कति अंकाः सन्ति? षडंकाः सन्ति। रामाभ्युदय नाटक विषये शारदातनयाः भावप्रकाश ग्रन्थे किम् अवोचत्? षडंकं दृश्यते लोके रामाभ्युदय नाटकम् इति। खेमेन्द्रः रामाभ्युदय नाटकस्य रसोत्कृष्टत्वं विषये सुवृत्तितिलक इति छन्दग्रन्थे किम् अवोचत्? यत्त्वन्नेत्रसमानकान्तिसलिले मग्नं तदिन्दीवरम् मेघैरन्तरितः प्रिये तव मुख छायानुकारी शशि। येऽपि त्वद्गमनानुकारिण गतया ते राजहंसाः गता। त्वत्सादृश्यविनोद मात्रमपि मे दैवेन न क्षम्यते। ध्वनिकार आनन्दवर्धनः रामाभ्युदय नाटक विषये किम् उवाद? रक्तत्वं नवपल्लवैरहमपि श्लाघ्यै प्रियायाः गुणैः त्वमायान्ति शिलीमुखाः स्मरधनुर्मुक्ता सखे मामपि। कान्तापादतलाद्रुतिस्तव मुदे तद्वन् ममाप्यावयोः सर्वं तुल्यमशोक केवलमहं धात्रा शशोककृताः। ध्वन्यालोकलोचन टीकायाम् अभिनवगुप्तः रामाभ्युदय विषये किमुक्तवान्? यदुक्तं कथामार्गे न याति क्रमाः इति रामाभ्युदये नाटके यशोवर्मणा इति। रामाभ्युदयं नाटकं सम्प्रति उपलभ्यते न वा? रामाभ्युदय नाटकं सम्प्रति नैव उपलभ्यते। अद्य एतावत् पर्यन्तं 35 भागस्य विषये वयम् आलोचनां कृतवन्तः। श्वः 36 भागस्य विषये वयम् आलोचनां करिष्यामः। अतः सर्वेभ्यः धन्यवादाः। नमो नमः।